शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कम् गजाननमहर्निशम् अनेकदन्तम् भक्तानाम् एकदन्तमुपास्महे। श्रीशिवसहस्रनामस्तोत्रम्। वासुदेव उवाच। ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राह विप्रर्षिर्नाम सङ्ग्रहमादितः। उपमन्युरुवाच। ब्रह्मप्रोक्तैः ऋषिप्रोक्तैर्वेद वेदाङ्गसम्भवैः सर्वलोकेषु विख्यातम् स्तुत्यम् स्तोष्यामि नामभिः।